यशद्वरदवक्ताक्षपारिसज्जापरिष्यितम् विघ्नं निघ्नं च तदतं विश्वक्षीणं समाक्षये गोविंद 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 अद्य श्री भगवतो महापुरुषस्य आद्य ब्रह्मणा विजय प्राप्ति श्वेतवराह कल्पे वैवस्वतमन्वन्तरे कलियुगे प्रथम पादे जम्बोद्वीपे भरतवर्षे भरतखण्डे मेरोः अश्विन्नवर्तमानि व्यवहारके चान्द्रमानेन प्रभवादि षष्ठ संवत्सराणां मध्ये श्री क्रोधीनाम संवत्सरे उत्तरायणे ग्रीष्म ऋतु आषाढ़ मासे शुक्लपक्षे तृतीयायां वासरः वासरस्तु इंदुवासरस्तायां आश्लेषा नक्षत्रयुक्तायां शुभ नक्षत्र शुभयोग शुभकरण एवं गुण विशेषण विशिष्टायां अस्यां शुभतिथौ श्री भगवताख्याय भगवत्कैंकर्यरूपं श्रीमन्नारायण प्रीत्यर्थं श्री भोग श्रीनिवास समेत श्री पद्मावती दिव्य श्री चरणारविंदयोः राजराष्ट्र अभिवृद्ध्यर्थं लोकक्षेमाभिवृद्ध्यर्थं सर्वेषां महाजनानां क्षेम श्रीरवीर विजयारोग्य अष्ट ऐश्वर्याभिवृद्ध्यर्थं धर्मार्थ काम मोक्ष चतुर्विल फल पुरुषार्थ सिद्ध्यर्थं इष्टकाम्यार्थ सिद्ध्यर्थं मनोवांछता फल पूर्ण फल सिद्ध्यर्थं राजद्वारे सर्वकार्यानुकूल सिद्ध्यर्थं श्री पद्मावती परिपूर्ण कटाक्ष सिद्ध्यर्थं श्री पद्मावती दिव्य श्री चरणारविंदयोः प्रातः काल कल्याणोत्सवांग आचार्य मुखेन कारयिष्ये।
इदं ब्रह्म पुनेमहे वैश्वदेवे पुनते देव्यागात् यस्वे भक्त्वे तनवो वेदपृष्ठाः तजामदन्तः सदमाद्देशो भजग्गस्यामपतयो रजीनां वैश्वानरो रश्मिभिर्मा पुनातु पातप्राणे सितोमयो भूः या वा पृथिवी पयसा पयोभिः ऋतावतिर्यज्ञे पुनातां बृहस्पतिर्वरिशिष्टिभिः वरिशिष्टैर्देवमन्विभिः अग्नेकत्वे अपुनाहिमा येन देवा अपुनात तेनापो दिव्यं गतः तेन दिव्येन ब्रह्मणा इदं ब्रह्म पुनेमहे यस्वाबाणैरुद्येते ऋषिभिः संवृतो रसं सर्वकं सुतराते तदपादरस्य पावमाने स्वस्तयनेः सुदगायगतस्तुतेः ऋषिभिः संवृतो रसः तस्मै सरस्वते दुहे क्षीरकं सर्पिर्मदोगमं पावमाने स्वस्तयनेः सुदगायुपयस्वते ऋषिभिः संवृतो रसः ब्राह्मणे समुदकं हितं पावमाने त्वनन्तुमा इमं लोकमदागमं कामान् समुद्दयन्तु नः देवे देवे समावृताः पावमाने स्वस्तयनेः सुदुगायगतश्चितः ऋषिभिः संवृतोरतः ब्राह्मणे समुदकं हितं येन देवा पवित्रेण आत्मानं पुनते सदा तेन सहस्रदारेण पावमानं पुनन्तु मां प्राजापत्यं पवित्रं ततोद्यातं हिरण्मयं तेन ब्रह्मपितो भयं भूतं ब्रह्म पुनेमहे इन्द्रश्च एवे सकमा पुनातो सोमश्च चमेत्या यमो राजा अप्रमुरा पुनात जातवेदामोज्जयन्त्या पुनात ओं भूर्भुवस्वः तत्संयोरावृणीमहे गातं यज्ञाय गातं यज्ञपतये दैवे स्वस्तिरस्तुनः स्वस्तिर्मानुषेभ्यः ऊर्ध्वं जगातवेषजं सन्नो अस्तुधिपते संचतुष्पते ओं शान्तिः शान्तिः शान्तिः। संदिव्येनादिरोचनेन विश्वाबाहि प्रतिशतदशः सञ्जयस्वा प्रजाबोधयनमुच्चारिष्टमहते सौभागाय माचारिषदुपसत्तात् अग्ने ब्रह्माणस्ते यः सन्तु मान्ये त्वामग्ने वनते ब्राह्मणाग्ने शुभो अग्ने संवराने भवानः सपत्नानो अभिमाददित्यस्वे गजेदाहृत्यप्रायुच्छन् इहैवाग्नेधारया रजम्मात्वा निक्रन् पौरवजतो निकारिणाः क्षत्रमग्ने सुयमामत्ततुभ्यापसत्ता वर्धतान्ते अनिष्टुतः क्षत्रेणाग्ने स्वायुस्सग्रावस्वमित्रेणाग्ने मित्रधेयतस्व सजातानां मध्यमस्थायेधिराज्ञाविहव्योदिः अतिनिह अतिश्रद्धोच्चत्यमत्यरातिमग्ने विश्वाह्यग्ने दुरितादकस्वतास्मं व्यग्सकवेरग्रयिन्दाः अनादृश्यो जातवेदा अनट्टुतो विरालग्नक्षत्रवृद्धिः विश्वा प्रपञ्चमानशेर्भयः शिवाभिरद्यपरे पाहिनो वृदे बृहस्पते सवितर्बोधयेनङ्गसग्गसेतं चित्सन्तराङ्गसग्गशेषाधि वर्धयेनं महते सौभागाय विश्वाय नमनो मदन्तु देवाः अमुत्र भोजा तदयद्यमच्च बृहस्पते अभिदस्ते रमञ्चः प्रत्योगतामस्विनामृत्यमस्माद्देवानामग्नेऽपिषजातसेभिः उद्वयं तमासस्परिशौपश्यन्त उत्तरम् एवं देवत्रासूर्यमगन्मज्योतिरुत्तमम् ऊर्ध्वास्तसमितो भवन्त्योर्ध्वा शुप्राशोचेग्यश्यग्नेः युमत्तामासु प्रदेकस्य सोनोः तनो न पादसोरो विश्ववेदा देवो देवेषु देवः पथो आनत्वमध्वा आघृतेन मध्वा आयज्ञक्षसे प्रेराणो नरासज्ञोषो अग्ने सुकृद्देवस्य पिता विश्ववारः अच्छाजमे आदसवासा कृतेन वानो वण्डिर्नमास
अग्निङ्गस्य च अद्धरेषु प्रयत्सु स यक्षदस्य महिमानामग्नेस्य ये मन्त्रासु प्रयताः वसुश्चेदष्टो वसुजातामश्च द्वारो देवीरन्वस्य विश्वे अव्रता ददन्ते अग्नेः गुरुव्यजसोधाम्ना पत्यमानाः ते अस्य जोषणे दिव्येन योना उषासमत्ता इमं यज्ञमावतमध्वरन्नाः देव्या होतर ऊर्ध्वमध्वरं नोऽग्न्याज्योक्तामभिक्रीणीतं कृणतन्नष्टम् विश्वो देवीर्बर्हिर्दग्धसातन्त्विलातरस्वते भारति महे गृह्णान तन्नस्तुरेवमद्भुतं पुरुक्षस्तष्ठा शबीरं राजस्पोषं विश्यातु नाभिमस्मै वनस्पते वासृजारनत्पना देवेषु अग्निर्हव्यग्धसामितासु उदयाति अग्ने स्वाहा गुणहिजा वेदयन्द्राय हव्यं विश्वे देवा अविरजं जोषन्ताम् देवो अन्नारयवृतस्य मेधा स्वेषच्चेदत्तनयुतामभिश्वेः देवाय वे समानतो वितस्तरविश्वे नरस्य पत्यानि जग्रुः राजेन जं जग्यतो रोदासि मे राजे देवे दुशनादाति देवम् अधावाजं नियतश्चदस्वा उत श्वेतं वसुदितं निरग आयुरग्रे गायज्ञप्रे साकं घट्मनासा यज्ञं शिवो न यद्भिः शिवाभिः त्वयाभिर्यासेदास्वाग्समक्षा न यद्भिर्वायिष्टयदुरोणे निनारयज्ञसुभोजातं युवश्चरवेदङ्गव्यमस्वं चरादाः वाजोजेते दगतृणोरदादत्तेभिरागाहि नियत्वान् सोमावेदय एकाजादसवित्तस्य भूते द्वाभ्यामिष्ठय विज्ञासते च तिरस्रभिश्च वासे त्रग्गसता आचनयुद्भिर्वाजैहता विमुञ्च यत्वा अन्वाज आहग्गयग्ग शुक्रो आजामिते नन्दा आयुसंवतो गृहम् आयो शुक्रो आजामिते मध्वो अग्रं दविष्टिषु आया आयुसोमावेदय स्वारुहो देव न युत्वात आनो न युद्भिस्तदनेभिरध्वरग्गसहस्रणे भरुपायाः यज्ञम् वायो अस्मिन् सवने मादयश्च यूजं पादस्तभिः सदा नः तवावाजरतस्पथेस्तष्टध्यामादरद्भुत अवाग्स्यावृणीमः हिरण्यगर्भयत्तेषः नद्योरुग्रापृथिवेजादृक्लायेन स्वस्थभितं येन नागाः यो अन्तरिक्षे रजादो विमानः कस्मै देवाय विधेम यङ्क्रन्दावादस्तभाने अभ्येक्षेतां मनादारे जामाने यत्रादिशूरवेदो विभादेस्मै देवाय विधेम आपो हयद्बृहतेर्वित्तमायं गर्भं ददा आनाजरयन्तेरग्निम् ततो देवानाग्समावत्तदा सुरेकस्मै देवाय विधेम यश्चिदापो महिना पर्यवच्चदक्षं ददा आनाजनयन्तेर्यज्ञं यो देवेष्वते देवकासीत्मै देवाय विधेम मानो हिग्गसे जनिताय पृथिव्यायो वाजवग्गसप्तधर्माजजान यच्छापच्छन्द्रा बृहतेर्जजान तस्मै देवाय विधेम प्रजापतेरन्तु तेऽन्यो विद्वा जातान परिता बभूव यद्गामात्यजगमत्तनोऽस्त्ववैगस्यामुपदायोरयीनाम् अग्नायोग्गरपवधासवोर्जविषं जनः आरेभादस्वदुच्छुनाम् अग्निपवस्वस्वपास्मे वर्चस्व वीर्यं दधद्रयं मयुपोषम् अग्निर्हिपवामानपाञ्चजन्यपुरोहितः तमेमहे महागयम् अभित्वा आसूरनो नमो दुद्धाय पदे नवाः ईशानमस्तकादस्वद्रथमेधानमिन्द्रदत्तुषाः अद्वा वा अन्यो दिव्यो न पार्थिवो न जातो न जानुष्यते अस्वाजन्तो मघवन्निन्द्रवाजनो गव्यं दद्वा अवामहे स्वामित्य अवामहे सहतौ वाजस्यकारपाः स्वां रुद्रेष्वदत्त्वाजन्नरत्वाङ्काष्ठाः सुर्वातः सत्त्वन्नक्षत्रवज्रास्तद्
दृष्टयामहस्तावानो अद्रिवः नामस्वर्गरत्यामिन्द्रसङ्केरसत्रावाजन्यजग्विषे तया नक्षत्र आपो वदोते तदा वृतस्तखा तया चष्टया वृत तस्यादत्योमदानामग्रजट्टो मच्छतं दातः दृक्लाचेदारुजेवतो अभेरुणस्तके नाम विताचारितॄणां ततं भावाश्युतय यज्ञायज्ञावो अग्नय गिरा गिराय दक्षाद प्राप्रावयमृतं जातवेदं भजं मित्रं न सत्कजम् ऊर्जो न पादग्गदहिरायमस्मयोत्तादे महव्यदादय भुवत्ताजे अष्टभिता भुवत्सुतभुतत्राता तनूनाम् संवत्सरो ओजि परिवत्सरो ओजि दावत्सरो ओजि द्वत्सरो ओजि वत्सरो ओजि उडदस्ते कल्पन्तामहोरात्रास्ते कल्पन्तामर्धमासास्ते कल्पन्ताम् मासास्ते कल्पन्तामतवस्ते कल्पन्ताग्गसंवत्सरस्ते कल्पताम् प्रेत्यायत्ते सञ्जाञ्च प्रजातारजा सुपर्णजिताजितया देवतायाङ्गरस्वध्रुवस्येदा समिद्धो अञ्जन्ततारं मतेनां गतमग्ने मधो मन्त्रिङ्गामानः आदेवान्वायवेदो देवानां वक्ष्यप्रयमानदत्तम् हृदयनाञ्चं सम्पदो देवजानां प्रजानं वाज्यप्रेतदेवान् अनत्वा सप्ते प्रतिशतचन्दाग्रस्वधामस्मै यजमानाय देहि ईष्टजातिबन्धश्च वाजुन्नादुत्तसमेजत्सप्ते अग्निष्ट्वा देवैर्वभिस्सजोषा अप्रीतं मन्यं वहत जातवेदाः तीर्णं बर्हिः सुष्टरेः माजुषानोर्पतु प्रधामानं पृथिव्याम् देवेभिर्युत्तमदेदिस्सजोषा अस्योनं कृण्वानासु विते दधतु एतावो वस्सुभगा विश्वरोपाविपक्षो विश्वयामाना उदातैः विश्वास्तते कवटः शुम्भमाना द्वारो देवेश्वप्रायणा भावन्तो अन्तरामित्रावरो नाचरन्ते मुखं यज्ञानामभिसंविधाने शासवाग्यजुगरन्नासो शिल्पेरतस्य योनाजगस आदयामि प्रथमा वा अग्रसरसिना सुवर्णा देवो पश्यन्तौ भुवानानि विश्वा अपि प्रयं चोदाना वाम्यमाना होता राज्योतिप्रदिशा आदिसन्ता आदित्यैर्नो पारते यज्ञसरस्वतेतः रुद्रैर्न आवेद लोप उदावचभिर्प्रजोषा आयज्ञं नो देवेरमुते दत्ता द्रष्टा वीरं देवका मुञ्जजानत्तुरर्वा आजायत आसुरस्वाः त्वष्टेदं विश्वं भुवानं जजानभः कर्तारामः यक्षहोतः स्वो गतेन त्मन्ना समन्त उपादेवां पातयेतो वनस्पतिर्देवलोकं प्राजानन्नग्निना हव्यास्वदिताने वक्षे प्रजापतेस्तपासा वावृदारः सद्यो जातो दादिषे यज्ञमग्ने स्वाहा आगतेन अभिषा पुरोगाय इराद्य विरादन्तु देवाः केतं कृण्वन्ना केतवेपेशो मर्या अपेशसे समुषद्भिरजायथाः धीमोदस्येव भवति प्रदेकं यद्वर्मे याते समधामुपस्थे अनाविद्यया तन्वाजयत्वग्गदत्त्वा वर्माणो महिमापे भक्तो धन्वाना का धन्वाना जिञ्जायेम धन्वाना तीव्राः समदो जयेम धनुःशत्रोरपकामं कर्णोति धन्वाना सर्वा अप्रतिशो जयेम ते आचरन्ते समाने वजोषमा वा पुत्रं वेवतामुपस्थे अपसद्रोऽन्विद्यताग्रसंविधाने आत्रेयमे विस्फुरन्ते अमित्रान् भक्षन्ति वेदागाने गन्ति कर्णं प्रियग्रसखायं परिषध्वजानाम् योषे एव सन्ते वितता तन्वन्ध्या इयग्रसमाने पारयन्ते अहिरिव भोगे पर्येति बाहुं जायाहेम्बारिपदमनः अस्तग्नो विद्वा वयुनान् विद्वान् पुमान् पुमा अग्रसम्परिपात विश्वतः
तत्त्वेनां पिता भगवरस्य पुत्रस्य च करुणाति समाना भगत्य विशतिः शङ्काप्रदानात् सर्वाः पृष्ठेण नन्दोदयति प्रसूतः सुपर्णं वत्ते मृगो अस्यादन्तो गोभिस्सन्नद्धः पतति प्रसूतः यत्र नरस्सञ्च विचद्रवन्ति तत्रास्मं भ्रमिषावः जग्गसन् वनस्पते वीड्वं गोहि भूया अस्मत्शाखा प्रतरणस्य वीराः गोभिस्सन्नद्धो अथ वेलयस्त्वास्ताते जयध्वजत्वानि तते तिष्ठन्नयति वाजनः पुरो यत्र यत्र कामयते जुषारतिः अभिसूनां महिमानं वनायतमनः पश्चादनो यच्चन्दरध्वजाः आजङ्गन्ति सान्वेषां जगनाौ उपाजघ्नते अस्वाजने प्रचेदुषोऽश्वान्तमन्तुदोदय उपस्वादय पृथिवीमुतद्यां पोरुद्राते वनुधां विष्टयितं जगाते यदन्तपेतजोरुन्द्रेण देवैर्दूरान्तवीयो अपासेद शत्रून् यदक्रन्दप्रथमं जायमानवज्जं समुद्रादुतवापुरीषात् सेनस्य पक्षारिणस्य बाहुपस्तुत्यं महे जातन्ते अर्वन् यमेन धत्तं तृतयेन मायनगिन्द्रायेनं प्रथमो अद्य तिष्ठते गन्धर्वोत्तरधनामागभ्याः शूरादस्वं वसवो निरातिष्ठ असिजमोऽस्यादित्योर्वर्णचित्रतो हुक्येनं व्रतेन असि सोमेन समजा विपृत्त आगस्ते त्रीणि दिविबन्धनानि त्रीणि ताहुर्दिविबन्धनानि त्रीण्यप्सु त्रीण्यन्तस्य मुद्रे इत्येवमेव रोनच्छन् सर्वन्यत्रादाहुः पारमं जनित्रम् माते वाजन्नभमार्जनानि मा सफना अग्रशनतरुनिधाना अत्राते भद्रारसना पश्यमतश्चयाभिरक्षन्ति गोपाः आत्मानं देवनादरदजनामवोदिवा पतयन्तं पतङ्गं शिरो अपश्यं पतिभिस्सुगेभिरेणुभिर्जगामानं पतत्रि अत्राते रूपमुत्तममापश्यं जगेशमानमिष आपते गोः यदा ते मत्तो अनभोगमाललादिग्गदिष्टवोषधीरजीकः अनुत्वारथो अनुमर्यो अर्वन्नगावो नपगः कणीनाम् अनुव्राता दत्यवादक्षमे यरणो देवा मामिरवीर्यन्ते हिरण्यशृङ्गोजोच्यपादवनो जवारयिन्द्र आसीत् देवायदस्य विरद्यमायन्यो अर्वन्तं प्रथमो अद्य तिष्ठते ईर्मान्तादज्जलेकमध्यमादग्गरुदानादो दिव्यासो अत्याः अग्रजा एव श्रेणसो यदन्तयदाक्षेषद्दिव्यमद्वमश्वाः तव शरीरं पतयत्वर्वन्तवा चित्तं वाताय भद्रजेमान् तव शृङ्गानविट्टेतावरुत्रारण्यरजपुराणाचरन्ते उपप्राघाच्च शानं वाज्यर्वादे भद्रे च पनाचादिध्यानः अजः पुरोणे जतेनापेरच्चानो पश्चात् कवयो यन्ति रेभाः उपप्राघात् परमं यत्तदर्थमर्वाव अच्छापितरं मातरं च अद्या देवाञ्जुष्टातमोहजम्या अतदस्ते वार्याणि समिद्धो अद्य मनोडोदोण देवो देवान्यादजातवेदः आचवः मित्रमगच्छ कित्वां द्वन्द्वोदकविराजप्रदेताः तनो न पात्मतरदश्च यानान्मध्वाधमञ्जन् स्वाजया जग्वा मन्मानदेवरुदयज्ञमन्दन्ते वक्त्राजकुनुङ्गध्वरन्नाः नरासग्गदस्य महिमानामेषामुपस्तोषामयजतस्य यज्ञैः ये सुप्तदा वस्तुजा योदिगन्धा स्वतन्त्रदेवा भजानि हव्या आजक्वान एढ्यो वन्दच्चायाज्ञग्नेमसोभिः सजोषाः त्वं देवानामजयक्वहोता स येनाञ्जक्षेषितो यजीजान् प्राचीनं वर्गे प्रतिशा पृथिव्यावस्तोरस्यावृज्यते अग्रे अन्नाम् यो प्रदते वितरं वरेजो देवेभ्यो अदितयस्योनम् रजस्वतीरुर्विजा विश्राजन्तां पतिभ्यो रजराजः शुम्भमानाः
देवीद्वारो प्रगतिर्विश्वमन्वा देवेभ्यो भवत सुप्राजनाः आशुष्वजन्ते जते उपागे उषासनत्तासदतान्योनो दिव्यजोषाणे प्रगतिषु रुक्माधश्रयग्शुक्रपि सम्दधाने देव्याहोतारा प्रथमा सुवाचामिमाना यज्ञं मनोषो यजद्धे प्रचोदयन्ता विदधेषकारो प्राचीनं ज्योतिप्रतिशादिशन्ता आनो यज्ञं भारतेतु यामेत्युला मनुष्वते चेतयन्ति तिस्रो देवीर्बर्हिरेदग्गस्योनग्गसरस्वतीः सपादः सदन्तो येमेऽद्यावापृथिवे जनित्रे रूपैरपिग्गसद्भुवानानि विश्वा मज्जोदर्शितो जजेजान् देवं दष्टारमहयक्षि विद्वान् उपावासृजत्मन्याधमञ्जन् देवानां पादारतुता अवेग्यसे वनस्पतिः समिता देवो अग्निस्वदन्तु हव्यं मदो नाघतेन सद्यो जातो व्याममेदयज्ञमग्निर्देवानामभवत्पुरोगाः अस्य होतु प्रतिश्रुतस्य वाचिस्वाहा गतग् अविरादन्तु देवाः अग्नये गायत्रायद्रवतेराथं तराजाष्ठाकापालयन्द्रायत्रैष्टो भाजपञ्चदशाजपारुहातयेकादशकपालो विश्वेभ्यो देवेभ्यो जगादेभ्यः सप्तदशेभ्यो रूपेभ्यो द्वादशकपालो मित्रावरुणाभ्यामानुष्टुपाभ्यामेकविघ्नसाभ्यां वैराजाभ्यां पयस्य बृहस्पतये पान्तायत्र नपाजादाक्वराजरुस्य मित्र औष्टे आयत्र यत्र गदाजारैवताजद्वादशकपालप्राजापत्यप्रचुरुदत्ते विष्णोपत्ते चरुरक्षये वैश्वानराजद्वादशकपालो नो मध्या अष्टाकपालः आग्नेय कृष्णाग्रे वच्चारद्वते मेषे बभ्रश्चौम्यपोष्टश्चामस्वेदविट्टोभार्गस्पत्यशिल्पो वै त्वदेवः अयन्द्रो अरुणो मारुतकल्माट अयन्द्राग्नः सग्रहेतो दोरामच्चावित्रो वारुणकृष्ण एकासुतिपात्पेत्वाः अग्नयेनैकवते रोहिताञ्जरणड्वानदोरामोदावित्रो पौष्णौ राजतनाभे वैश्वदेवो विशङ्गौ ओदुपरो मारुतकल्माट आग्नेय कृष्णाजद्दारद्वते मेषे वारुणप्रेत्वाः अस्य जरासोदमामरित्रार्चद्धूमासो अग्नयः सुचेतयः स्वात्रासो भुरन्यवो वनर्षदो वायवो न सोमाः अराजो धूमकेतवो वाताजूता उपद्यवि यथन्तवृताग्नयाः यजानो मित्रावरुण यजा देवावृतं भृगत् आग्नेयक्षिस्वन्दमम् इक्ष्वाहिदे वहूतमाौ अश्वाौ अग्नेरथेरेव योता पूर्वस्यादः द्वे विरूपे जरदस्वर्थे अन्यान्या वत्समुपाधापयेत् हरेरन्यस्यां भवति स्वधाव अंशुक्रो अन्यस्यां ददृशे सुभर्चाः अयमिह प्रतमोधाय दातविर्होता अजट्टो अध्वरेष्वीड्याः यमप्रावानो मृगावो वरुरचर्वणेणचित्रं विभ्वं विषे त्रीणि सता त्रिसहस्राण्यग्निं तृग्गसच्छा देवानवाचा सपर्यन् औक्षन् घृतैरस्त्रेणन्भरिगरस्मादिद्योतारण्यासादयन्ता मूर्धानं दिवो आरथिं पृथिव्या वैश्वानरमत आजातमग्निं कविज्ञसम्राजमतेतं जनानामासन्नापात्रं जनयन्त देवाः अग्निर्वृत्राणि जङ्घनद्रविणः सुर्वे पन्यजा समिद्धः शुक्र आगूतः विश्वेभिः मध्वग्नयन्द्रेण वायुना पिबा मित्रस्य दामाभिः आयदिशे नृपतं तेज आनस्य चिरेतो निषिक्तं जौरभीके अग्निस्सर्धामनवद्यं युवानङ्गस्वाद्यं जनयः सूदयच्छ अग्नेसर्धमहते सौभागाय तपज्जुम्नान्युत्थानमानि सन्तो सञ्जास्पत्यग्सुयममाकृणट्वसत्रो जतां प्रतिष्ठामहाग्रसि त्वाग्रहिन्द्रतामर्कशोकैर्वा ब्रह्महेमहेन श्रोष्यग्ने इन्द्रन्नत्वा सपासा देवता वाजं प्रणन्ति राजधानतामाः
द्वे अग्ने स्वाहुत प्रयातन्ततो रजाः यन्तारो ये मघवानो जनानामूर्वान्दयन्तगोणाम् श्रुतिश्रुत्कर्णवर्णे विद्देवैरग्ने सयावाभिः आसीदन्तवर्गिषे मित्रो अर्यमा प्रातर्यावानो अध्वरम् विश्वेषामदेतर्यज्ञयानां विश्वेषामदेधर्मानुषाणाम् अग्निर्देवानामवावृणानः सोमृळेको भावतु जातवेदाः महो अग्ने सामिधानस्तु सर्वण्यनागामित्रे वरुणे स्वस्तये श्रेष्ठ अस्याम सवितुः सवीमनि तद्देवानामवो अद्यावृणीमहे आपश्चित्पिप्यस्तर्यो न गावो नक्षन्नृतञ्जारितारस्त इन्द्रा याहि भाजन्ननियतो नो अच्छात्वग् यदि विद्ययासे विभाजान् गाव उपावतावतं महे यज्ञस्यारप्सुधा उभाकर्णा हिरण्यजा यदद्यसोर उदितेनागामित्रो अर्यमा सुवाति सविता भगाः आसुतेशं तदश्रयक्रोदस्योरभिश्रयं प्रसादाधीतवृषभं तं रत्नताजं वेणोदयते आदिष्टन्तं परविश्वे अभूषन् श्रियोपसानश्चरतिस्वरोचिः महत्तद्दृष्टो असुरस्य नाम विश्वरूपो अमृतानि तस्थौ प्रभो महेमन्दमानाजान्तसोच्चा विश्वानाराय विश्वाभुवे इन्द्रश्चयच्च सुमाकग्गोमयश्रवो ढृण्णञ्चरोदासी सपर्यतः बृहन्नतिद्मयेषां भूरिसस्तं मृदुस्वरुः येषामिन्द्रो युवासखा इन्द्रे हिमच्छन्दतो विश्वे विश्वमपर्वभिः महो आविट्टिरोजस इन्द्रो वृत्रमा प्रणोच्छब्दानेति प्रमायनाममिनाद्दुत्पहनेतिः अहं व्यग्समुदग्वने अश्वाविद्येनाकणोद्भ्राम्यानां कुतस्त्वमिन्द्रमाहेनः सन्ने गोया सत्पथे किन्तायुत्थ सम्पृच्यते समरानः शोभानैर्वोचस्तन्नो अरिवोजत्ते अस्मे महा इन्द्रोजवोजस कदाचनस्तरीरासि कदाचन प्रयुज्यसि आदत्ता इन्द्राय वप्पनन्ताभियवूर्वं गोमन्तं तिदृक्षान् सकस्वङ्गे पूर्वपुत्रां महेग्सहस्रधारां बृहतीं दुदुक्षन् मां ते धियं प्रवारे महो महीमश्चस्तोत्रे दिशनायत्तानज तमुत्सवे च प्रथवे च तहिमिन्द्रं देवातः सवासमदन्नो विभ्रान् पृगद्देवद सौम्यं मद्दायद्दत्यज्ञपात अविकृतं वाताजो अभिरक्ष्यादित्वना अप्रजापोषपुरुधा विराजति उदत्यं जातवेदसं देवं वाहन्ति केतवाः गृहे विश्वाय सूर्यं येनापावकचक्षास पुरण्यं दञ्जनाौ अनो तं वारुणपश्यासि देव्या अध्वर्यो आगातरथेन सूर्यत्वज मद्वा यज्ञगसमं जाते तं प्रत्नताजं वेणश्चोदयच्चित्रं देवानाम् आन इलाभिर्विदधेर्दस्य विश्वानारस्य पिता देवजेतु अपि यथा युवानो मत्सातानो विश्वं जगातपित्वेवानीशा यदत्तगच्छावित्रगन्नुतगा अभिसौर्या सर्वं तदिन्द्रदेवसे तरणर्विश्वदर्शतो ज्योतिष्कृतादिसूर्य विश्वमाभाजिरोचनं तत्सूर्यस्य देवत्वं तन्माहित्वं मज्जागत्तोर्पिता तग्गसञ्जाभार यदेदत्तहरितः सदस्तादाद्रात्रीवासस्तनुतेऽसिमस्मै तन्मित्रस्य वरुणस्याभिचक्षे सूर्यो रूपं कृणुते द्यौरुपस्थे अनन्तमन्यदृशादस्य पादकृष्णमन्यद्धरितः सम्भारन्ति वन्महा आदिसूर्यबलादित्यमहा आसि महस्ते सतो माहिमापानस्य तयद्धाते एव महा आसि वक्षोर्यस्रवाद महा आसि सत्रादे एव महा आसि मन्नादेनाम सूर्यपुरोहितो विभुज्यो दरदाभ्यं श्राजन्त इव सूर्यं विश्वेदन्द्रस्य वक्षत वसो न जाते जनामान ओजसा प्रतिभागं न देदिमा अद्यादेवावुदिता सूर्यश्च न दग्गासप्रभृता न दावद्यात् तन्नो मित्रो वरुणो मामहन्तामदे दच्छन्त पृथिवे उदद्यौः
कष्टेन रजा च वर्तमानो न वेधयन्नमृतं मर्त्यं च हिरण्यजवितारथेन देवो याति भुवनानि पश्यन् प्रभावृजेषु प्रजापरिहिरेषामा विश्वते एवभिरेटयात् विषामक्तो रटतः पूर्वहूतौ वायुपूषा स्वस्तयेन युत्वान् इन्द्रवायो बृहस्पतिं मित्राग्निं भूषणं भगम् आदित्यान् मारुतं घनम् वरुणप्रापिता भुवन्मित्रो विश्वाभिरुतिभिः करदान्न सुरादतः अधीन इन्द्रेषां विष्णोऽथ जात्यानाम् इता मरुतो अश्वेन तं प्रत्नतायं वेणश्चोदयद्येदेवाधान इलाभिर्विश्वेभिश्वम्यं मध्योमादच्छर्षणे दतः अग्न इन्द्रवरुणमित्रदेवाः सद्धप्रन्तमारुतो विष्णो उभाना सत्या रुद्रो अदग्ना पूषा भगः सरस्वते जुषन्त इन्द्राग्ने मित्रा वरुणादे दिग्गश्च पृथिवी अन्ध्यां मरुतः पर्वतौ अपः उभे विष्णुं भूषणं ब्रह्मानस्पतिं भगन्नु सग्गसवितारामूतये अस्मे रुद्रामेघना पर्वतादो वृत्रहत्ते पराहूतो सजोषाः यस्सग्गसाते स्तुभते दाये भद्रयन्द्रज्येष्ठा अस्माउ आवन्तु देवाः सर्वाञ्च अद्याभावता इदत्रा आवो आर्धिपजामानो व्ययेयम् त्राद्वन्नो देवानुजिरोवकस्य त्राद्वं कप्तादावपदो यजत्राः विश्वे अद्यमुतो विश्वावूते विश्वे भवन्तोऽग्नयः समिद्धाः विश्वे नो देवा अवदागामन्त विश्वामद्रुद्रवीणं वाजो अस्मे विश्वे देवा शृणुते मग्गहवं मे ये अन्तरिक्षे युवपद्यविष्ठा ये अग्निजित्वा उत वा यजत्रा आसद्यास्मिन् वर्गषेमादयद्वं देवेभ्यो हि प्रातमं यज्ञेभ्यो मृतत्वग्गसुभसे भागमुत्तमम् आदिद्धामानग्गसवितर्व्योर्नषेणो चेनाजेभितामानुषेभ्यः प्रवाजुमच्छा बृहते मानेषा बृहद्राजं विश्वमारग्गरथप्राम् उदद्यामानयितः पत्यामानः यक्षसि प्रजज्यो इन्द्रावायो जुमे सुता उपप्रयोभिरागातम् इन्द्रावो वामुसन्तिः मित्रग्गाहो वे बोधदक्षं वरो नन्दरसादसं धियं घृता चेग्गसादन्त दस्रायुवागावस्तुताना सत्यावृत्तपर्यषः आयादग्गरुद्रवर्तनि तं प्रत्नतायं वेणश्चोदयत् विदद्यते सरमारुग्रमग्रैर्महिपादः पूर्व्यग्गसद्यग्गः अग्रन्नयसुदद्धक्षारनामच्छारवं प्रथमाजानदीगात् न हि स्पसमवेदन्नन्यमस्माद्वैश्वानरात् पूरयेतारामग्नेः हेमेणमवृदन्नमृता अमर्त्यं वैश्वानरं क्षयित्रादित्याय देवाः उग्रावे घनिना मृदा इन्द्राग्ने आवामहे तानो मृलादये दृधे उपास्मे गायतानरपवामानाये अन्दावे अभिदेवा यक्षते ये अद्वा इहत्ते मगवन्नवर्धन्ने साम्रे आरिभोजे गजिष्टौ ये अद्वा नूनमानुमदन्त विप्राट्विपेन्द्रथो मग्गसगानो मरुद्देः जनिष्ठा उग्रसगादे दुराजा मन्त्रभोजिष्टो बहुलाभिमानः अवर्धन्निन्द्रं मरुदच्च तत्र माता यद्वीरं ददनद्दनिष्ठा आतुणा इन्द्रवत्रहन्नस्माकमर्दमागाहे महान् महेभिरोतिभिः त्वमिन्द्रपदोत्तिष्ठभिविश्वादिस्फुताः अधस्तिहा जानिता विश्वतोराशित्तं तोर्यतरुष्यतः अनोते दुष्पं तुरजन्तमयदक्षोरेषन्नमातपा विश्वास्ते स्फुतस्तदयन्तमन्यवे वृत्रं यदिन्द्रतोर्वासि यज्ञो देवानां प्रत्येदिशुम्नमादित्यासो भवाता मृळजन्ताः आभोर्वाचेषु मदर्वा विद्यादग्गहोच्छिद्या वा विभो वित्तरासते अदब्धे विद्गवितप्पाय विट्वग्गशिवेभिरद्यपरे पाहिनो गयम् हिरण्यजग्वस्य वितायनं व्यास रक्षामाकर्णागसग्गसये सता रवे रजासुचाजो दध्रिरेवामद्धर्यमधो मन्दस्सुतासाः महावाजो नियुतो याकृच्छासुतस्यान्दसो मदाय गावोपावतावतं महे यज्ञस्यारप्सुधा
उपाकर्णा हिरण्यजा काव्याजो राजाने षट्कत्वा दक्षस्य दुरोण दृशादादाधदत्ता देव्या अध्वर्यो आगातग्ररथेन सूर्यत्वजा मध्वा यज्ञसमं जाते तं प्रत्नताजं वेणश्चादयते तिरश्चेनोरस्परेषामदस्वेधासे उपरश्वेधासेत् ऋतोधा आसन् महिमाना आसन् स्वधा अवस्था प्रयाति परस्तात् आरोजासे अपृणदास्वर्महज्जातं यतेनोपसो अदारयन् सो अद्वराज परेणेयते कविरत्यो न वाजादातये च नोहितः उब्जभिर्विद्रहन्तमाजामन्तानासिता गिरा आङ्गोषैरापिपासतः उपानः नभो गिरः शृण्वन्तपतस्तय शुभलेकाभावन्तुनः ब्रह्माणि मे मतयस्तज्ञासुतादस्सुष्मायप्तिप्रभृतो मे अद्रेः आसासते प्रुते हर्यन्तुत्ते मारेव तस्तानो अच्छ अनुत्तमाते मघवन्नतन्नुनत्तावावस्तु देवता पितानः अजायमानो न स तेन जातो जाने करिष्यात् न क्षिप्राबुद्ध्या तदिदा सभुवान सज्जेष्ठं यतो यज्ञोग्यस्तेरदन्नः श्रेयो वशीय आयुष्सम्भूतं भूतं क्षेत्रदेवनाभान् सम्भान ज्योतिष्मागस्तेन रोचनो रोचमानः शोभरः शोभमानः कल्याणः అవధరించగదయ్య అన్ని రసములు నీవు దివురుచునవ్వెనిరే తేనెమో విరసము అవధరించగదయ్య అన్ని రసములు నీవు దివురుచునవ్వెనిరే తేనెమో విరసము చక్కదనాన శృంగార రసము వెలయబ్బొమ జంకెనల వీర రసము చెలియ చక్కదనాన శృంగార రసము వెలయ బొమజంకెనల వీరరసము కలయురతి కాంక్షలను కరుణారసము కలయు రతి కాంక్షలను కరుణారసము అలరుమై పులకలను అద్భుత రసము అవధరించగదయ్య అన్ని రసములు నీవు దివురుచునవ్వెనిరే తేనెమో విరసము
ब्रह्मान् मे मतयः सग्रसुतासुष्मायत्ते प्रभृतो मे अद्रिः आस आसते प्रतिहर्यन्तु ते मारे एव हतस्तानो अच्छा अनुत्तमा ते मघवन्नकृण्णुनत्वा वा अवश्च देवता विदानः न जायमानो न स तेन जातो जाने करिष्यामि न क्षिप्रावृद्ध तदिदाथ भुवाने सज्ज्येष्ठं यतो जज्ञवुग्गस्ते षटं नः सद्यो जज्ञानो विहेम सद्यो जज्ञानो नुरीणादशत्रुनुनजं विश्वे मदन्त्यो मा आह मा वत्ता पुरो वसो गिरो वर्धन्तु या मम ॐ पूर्णाहुतिमुत्तमां जुहोति सर्वं वै पूर्णाहुतिः सर्वमेवाप्नोति अथो यं वै पूर्णाहुतिः अस्यामेव प्रतिष्ठति ॐ नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णुः प्रचोदयात् स्वाहा ॐ महादेव्यै विद्महे विष्णुभद्राय धीमहि तन्नो लक्ष्मीः प्रचोदयात् स्वाहा యౌవనమురాయలకు పెట్టని కోట అతివ యౌవనమురాయలకు పెట్టని కోట పతి మదన సుఖ రాజ్య భారంబు నిలుప పతి మదన సుఖ రాజ్య భారంబు నిలుప అతివ యౌవనమురాయలకు పెట్టని కోట పతి మదన సుఖ రాజ్య భారంబు నిలుప పతి మదన సుఖ రాజ్య భారంబు నిలుప కాంతకను చూపు మేఘంబులోపలి మెరుగు కాంతుని మనంబు చీకటి పాపను కాంతకను చూపు మేఘంబులోపలి మెరుగు కాంతుని మనంబు చీకటి పాపను ఇంటి చక్కని వదన మిందు బింబము విభుని వంతకను దోయి కలువల చొక్క చేయ ఇంటి చక్కని వదన మిందు బింబము విభుని వంతకను దోయి కలువల చొక్క చేయ అతివ యౌవనమురాయలకు పెట్టని కోట పతి మదన సుఖ రాజ్య భారంబు నిలుప పతి మదన సుఖ రాజ్య భారంబు నిలుప
కాయలకు